श्रीमन्नारायणीयं दशकं 98 निष्कल ब्रह्म उपासनम्। यस्मिन्नेतद्विभातं यत इदमभवत् येन चेदं य एतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। जन्मातो कर्म नाम स्फुटमिह गुणदोषादिकं वानयस्मिन् लोकानामूर्तये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्चक्तीररूपोऽपि च बहुतररूपो वभात्यद्भुतात्मा तस्मै कैवल्यदाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। गुरुवायूरप्पा शरणम्। नो तिर्यञ्चन्नमर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत् स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छे न विद्यमानं परमसुखमयं भाति तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। मायायां बिम्बितस्त्वां सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैः अपि सकलजगत् स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमट इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरदिदात्माभिदं तत्तु तत्त्वं प्रेक्षा मात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। सत्त्वेन सत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते या सावविद्या गुणफणिमतिवत् विश्वदृश्यावभासम् विद्या त्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यः त्रुटनपरशुतामीति तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। भूषासु स्वर्णवद्वा जगति घटशरा वादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुना प्यद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीता पद्मजाद्याः पुनरुचितबलीन् आहरन्तेऽनुकालम् येनैवारोपिता प्राङ् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्म प्रणामम्। गुरुवायूरप्पा शरणम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वाम्। गुरुवायूरप्पा शरणम्। सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगण व्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तर्निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्र प्रकाशम्। गुरुवायूरप्पा शरणम्। दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्टिपर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदा छिद्यसन्धावमानं चक्रं ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयोगात्। गुरुवायूरप्पा शरणम्। नारायणाखिलगुरो भगवान् नमस्ते।